शुद्धोऽसि बुद्धोऽसि निरञ्जनोऽसि संसारमाया परिवर्जितोऽसि संसारस्वप्नं त्यज मोहनिद्रं मदालसोल्लापनुवाच पुत्रम् शुद्धोऽसि रेता तनतेऽस्ति नाम कृतं हि ते अनयाधुनैव पञ्चात्मकं देहमिदं न तेऽस्ति नैवास्य त्वं रोदिषि कस्य हेतु न वा भवान् रोदिति विश्वजन्मा शब्दोय मायाद्य महिषसूनु विकल्प्यमाना विविधैर्गुणैस्ते गुणाश्च भवता सकलेन्द्रियेषु भूतानि भूतैः परिदुर्बलानि वृद्धिं समायान्ति यथेह पुंसः अन्नाम्बुपानादिभिरेव तस्य
तस्मात् न ते सि वृद्धिर्न च ते स्ति हानि त्वं कञ्चुकेशीर्यमाणे निजोऽस्मिन् तस्मिन् देहे मूढतां मा व्रजेथ शुभाशुभाय कर्मभिर्ते हमेतन् मदादिभिः कञ्चुकस्तेऽपि नद्ध तत्तेति किञ्चित् तनयेति किञ्चित्।